अथ अन्नसूक्तम्। ॐ अहमस्मि प्रथमजाऋतस्य पूर्वं देवेभ्यो अमृतस्य नाभिः यो मातताति स हि देवमावाह अहमन्नमन्नमदन्तमद्मि पूर्वभग्नेरपि दहत्यन्नम् यत्तौ हासाते अहमुत्तरेषु व्यात्तमस्य पशवः सुजम्भम् पश्यन्ति धीराः प्रचरन्ति पाकाः जहाम्यन्यन्न जहाम्यन्यम् अहमन्नं वशमिच्चरामि समानमर्थं परिगेमि भुञ्जते को मामन्नं मनुष्योदयेत पराके अन्नन्निहितं लोक एतत् विश्वैर्देवैः पितृभिर्गुप्तमन्नम् यदद्यते लुप्यते यत्परोप्यते शततमीसा तनूर्मे बभूव महान्तौ चरू सकृद्दुग्धेन पप्रौ दिवं च पृश्निपृथिवीं च साकम् तत्सम्पिबन्तो न मिणन्ति वेधसः नैतद्भूयो भवति नोकनीयः अन्नं प्राणमन्नमपानमाहुः अन्नं मृत्युन्तमुजीवातुमाहुः अन्नं ब्रह्माणो जनसंवदन्ति अन्नमाहुः प्रजननं प्रजानाम् मोघमन्नं विन्दते अप्रचेताः सत्यं ब्रवीमि वद इत्सतस्य नार्यमणं पुष्यति नो सखायम् केवलाघो भवति केवलादि अहं मेघस्तनयन्वर्षन्नस्मि मामदन्त्यहमद्यन्यान् अहगुंसदवृतो भवामि मदादित्या अधिसर्वे तपन्ति। हरिः ॐ।